भास्कराचार्य विरचिता लीलावती प्रथमखण्डः परिभाषाप्रकरणम्। प्रीतिं भक्तजनस्य यो जनयते विघ्नं विनिघ्नं स्मृतः तं वृन्दारकवृन्दवन्दितपदं नत्वा मतङ्गाननम्। पाटीं सद्गणितस्य वच्मि चतुरप्रीतिप्रदां प्रस्फुटां संक्षिप्ताक्षरकोमलामलपदैर्लालित्यलीलावतीम्। वराटकानां दशकद्वयं यत् साकाखिणीताश्च तस्रः ते षोडशद्रुमैहावगम्यो द्रह्मैस्तथा षोडशभिश्च निष्कः। तुल्यायवाभ्यां कथिता त्रिगुञ्जा वल्लस्त्रिगुञ्जोद्धरणं च तेष्टौ गद्याणकस्तद्वयमिन्द्रतुल्यैर्वल्लैस्तथैको घटकः प्रतिष्ठः। दशार्धगुञ्जं प्रवदन्ति माशावयै षोडशभिश्च कर्षं कर्षैश्च दुर्भिश्च फलन्तुलाज्ञाः कर्षं सुवर्णस्य सुवर्णसंज्ञम्। यवोदरैरङ्गुलमष्टसङ्ख्यैः हस्तोऽङ्गुलैः षड्गुणितैश्च चतुर्भिः हस्तैश्च चतुर्भिर्भवतीह दण्डः क्रोशः सहस्रद्वितयेन तेषां स्याद्योजनं क्रोशचतुष्टयेन तथा कराणां दशकेन वंशः निवर्तनं विंशतिवंशसङ्ख्यैः क्षेत्रं चतुर्भिश्च भुजैर्निबद्धम् हस्तोन्मितैर्विस्तृतिदैर्ह्यपिण्डे यद्वादशास्रं घनहस्तसंज्ञं धान्यादिके यद्घनहस्तमानं शास्त्रोदितामागमखारिकासा। द्रोणः सुखार्याः खलु षोडशांशः स्यादाढको द्रोणचतुर्थभागः प्रस्थश्चतुर्थांश इहाढकस्य प्रस्थः गृहद्वैकुडवः प्रतिष्ठः। शेषाः कालादिपरिभाषाः लोकप्रसिद्धया ज्ञेयाः। परिकर्माष्टकम्। लीलागलल्लोल कालव्यालविलासिने गणेशाय नमो नीलकमलामलकान्तये एकदशशतसहस्रायुतलक्षप्रयुतकोटयः क्रमशः अर्बुदमब्जं खर्वनिखर्वमहापद्मशङ्कवस्तस्मात् जलधिश्चान्त्यं मध्यं परार्धमिति दशगुणोत्तराः संज्ञाः सङ्ख्यायाः स्थानानां व्यवहारार्थं कृताः पूर्वैः। कार्यः क्रमादुत्क्रमतोऽथवाङ्क योगो यथा स्थानकमन्तरं वा। अये बाले लीलावतिमतिमतिब्रूहि सहितान् द्विपञ्चद्वात्रिंशत्त्रिनवतिशताष्टादश शतोपेतानेतानयुतवियुतांश्चापि वद मे यदि व्यक्ते युक्तिव्यवकलनमार्गे कुशला गुण्यान्त्यमङ्कं गुणकेन हन्यादुत्सारतेनैव मुपान्तिमादीन् गुण्यस्वधोधो गुणखण्डतुल्यस्तैखण्डकैः सङ्गुणितो युतो वा। भक्तो गुणः शुध्यति येन तेन लब्ध्या च गुण्यो गुणितः फलं वा। द्विधा भवेद्रूपविभाग एवं स्थानैः पृथग्वा गुणितः समेतः। इष्टो न युक्तेन गुणेन निघ्नो भीष्टर्न गुण्यान्वितवर्जितो वा। बाले बालकुरङ्गलोलनयने लीलावति प्रोच्यतां पञ्चत्रे कमितादिवाकरगुण अङ्काः कतिस्सिर्यदि रूपस्थानविभागखण्डगुणने कल्यासि कल्याणिनि छिन्नास्तेन गुणेन ते च गुणिता जाताः कतिस्सिर्वद। भाज्याद्धरशुध्यति यद्गुणस्यादन्त्यात् फलं तत्खलु भागहारे समेन केनाप्यपवर्त्यहार भाज्यौ भजेद्वा सति सम्भवेतु। समद्विघातः कृतिरुच्यतेऽथ स्थाप्योऽन्त्यवर्गो द्विगुणान्त्यनिघ्नाः स्वस्वोपदिष्टात् तथा परेङ्कास्त्यक्त्वान्तमुत्सार्य पुनश्च राशिम्। खण्डद्वयस्याभिहतिर्द्विनिघ्ने तत्खण्डवर्गैकयुता कृतिर्वा। इष्टो न युग्राशिवदः कृतिः स्यादिष्टस्य वर्गेण समन्वितो वा। सखेन वानाञ्च चतुर्दशानां ब्रूहि त्रिहीनस्य शतत्रयस्य पञ्चोत्तरस्याप्युतस्य वर्गं जानासि चेद्वर्गविधानमार्गम्। त्यक्त्वान्त्याद्विषमात् कृतिं द्विगुणयेन्मूलं समेतधृते
त्यक्त्वा लब्धकृतिं ददाद्य विषमात् लब्धं द्विनिघ्नं न्यसेत् पङ्क्त्यां पङ्क्तिरुते समेन्य विषमात् त्यक्त्वाप्तवर्गं फलम् पङ्क्त्यां तद्विगुणं नसेदिति मुहुर्पङ्क्तिर्ददं स्यात्पदम् मूलं चतुर्णां च तथा नवानां पूर्वं कृतानां च सखे कृतीनां पृथक् पृथक् वर्गपदानि विद्धि बुद्धिर्विवृद्धिर्यजिते त्रिजाता समत्रिघातश्च घनः प्रतिष्ठः साप्यो घनोऽन्त्यस्य ततोऽन्त्यवर्गः आदित्रनिघ्नस्तत आदिवर्गः त्रन्त्याहतोऽथादिघ्नश्च सर्वे स्थानान्तरत्वेन युता घनः स्यान् प्रकल्पितत्खण्डयुगं ततोऽन्त्यम् एवं मुहुर्वर्गघनप्रसिद्धौ आद्याङ्कतो वा विधिरेशकार्यः खण्डाभ्यां वाहतो राशेः त्रिघ्नः खण्डघनैक्ययुक् वर्गमूलघनः स्वघनो वर्गराशेर्घनो भवेत् नवघनं त्रिघ्नस्य घनं तथा कथय पञ्चघनस्य घनं च घनपदं च ततोऽपि घनात् सखे यदि घनेऽस्ति घना भवतो मतिः आद्यं घनस्थानमथा घने द्वे पुनस्तथान्त्याद् घनतो विशोध्य घनं पृथक् सम्पदमस्य कृत्या त्रिज्ञा ददाद्यं विभजेत् परन्तु पङ्क्त्यां नसेत् तत्कृतिमं च निघ्नीं त्रिघ्नीं त्यजेत् तत्प्रथमात् फलस्य घनं तदाद्याद् घनमूलमेवं पङ्क्तिर्भवेदेवमतः पुनश्च भिन्नपरिकर्माष्टकम् अन्योन्यहाराभिहतौ हरांशौ राष्ट्रोत्समच्छेदविधानमेवं मिथौ हराभ्यामपवर्तिताभ्यां यद्वा हरांशौ सुधिया त्रिगुण्यौ रूपत्रयं पञ्चलवस्त्रिभागः योगार्थमेतान् वदतुल्यहारान् त्रिषष्टिभागश्च चतुर्दशांशः समच्छिदौ मित्रवियोजनार्थं लवालवघ्नाश्च हराहरघ्नाः भागप्रभागेषु सवर्णननुसात् ब्रह्मार्धत्रिलवद्वयस्य सुमते पादत्रयं यद्भवेत् तत्पञ्चांशकषोडशांशचरणः सम्प्रार्थितेनार्थिने दत्तो येन वराटकाः कतिकदर्येणार्पितास्तेन वे ब्रूहि त्वं यदि वेत्सि वत्सगणिते जातिं प्रभागाभिधां छेदघ्नरूपेषु लवाह्ननिर्णम् एकस्य भागा अधिको न काश्चेत् स्वांशाधिको नः खलु यत्र तत्र भागानुबन्धे च लवापवाहे तलस्थहारेण हरन्निहन्यात् स्वांशाधिकोनेन तेन भागान् सांघ्रिद्वयं त्रयं व्यङ्घ्रीकीदृग्ब्रूहि सवर्णितं जानास्संशानुबन्धं चेत् तथा भागापवाहनम् अङ्घ्रिस्वत्रंशयुक्तः सनिजदलयुतः कीदृशः कीदृशौ द्वौ त्रंशौ स्वाष्टांशहीनौ तदनुविरहितौ तौ त्रिभिः सप्तभागैः अर्धं स्वाष्टांशहीनं नवभिरतयुतं सप्तमांशैः स्वकीयैः कीदृक् स्यात् ब्रूहि वेत्सि त्वमिह यदि सख्यांशानुबन्धापवाहौ योगोऽन्तरं तुल्यहरांशकानां कल्प्यो हरो रूपमहारराशेः पञ्चांशपादत्रिलवार्धषष्ठानेकीकृतान् ब्रूहि सखे ममेतान् एभिश्च भागैरथवर्जितानां किं स्यात् त्रयाणां कथयाशु शेषम् अंशाहतिश्चेदवधेन भक्ता लब्धं विभिन्ने गुणने फलं स्यात् सत्रंशरूपद्वितयेन निघ्नौ सप्तमांशद्वितयं भवेत् किम् अर्धं त्रिभागेन हतं च विद्धि दक्षोऽसि भिन्ने गुणनाविधौ चेत् छेदं लवं च परिवर्त्य हरस्य शेषाः कार्योऽथ भागहरणे गुणनाविधिश्च सत्रंशरूपद्वितयेन पञ्च त्रंशेन षष्ठं वद मे विभज्य गर्भीयगर्भाग्रसतीक्ष्णबुद्धिश्चेदस्ति ते भिन्नऋतौ समर्था वर्गे कृति गणविधौ तु गणौ विधेयौ हारांशयोरथपदे च पदप्रसिद्धे सार्धत्रयाणां कथयाशु वर्गं वर्गात् ततो वर्गपदं च मित्र घनं च मूलं च घनात् ततोऽपि जानासि चेद्वर्गघनौ विभिन्नौ शून्यपरिकर्माष्टकम् योगे खं क्षेपसमं वर्गादौ खं घवादितो राशिः
खहरस्यात् खगुणः खं खगुणश्चिन्तश्च शेषविदौ शून्ये गुणके जाते खंहारश्चेत् पुनस्तदा राशिः अविकृतः एव ज्ञेयः तथैव खेनो नितश्च युतः खं पञ्चयुग्भवति किं वदखस्य वर्गं मूलं घनं घनपदं खगुणाश्च पञ्च खेनो धृता दशचकः खगुणो निजार्दो युक्तस्त्रिभिश्च गुणितः खरतस्त्रिषष्ठिः प्रकीर्णकं व्यस्तविधिः छेदं गुणं गुणं छेदं वर्गं मूलं पदं कृतिं ऋणं स्वं स्वं ऋणं कुर्याद्दृश्ये राशिप्रसिद्धये अतस्वांशाधिको नेतु लवाढ्यो नो हरो हरः अंशस्व विकृतस्तत्र विलोमे शेषमुक्तवत् यस्त्रिघ्नस्त्रिभिरन्वितस्व चरणैर्भक्तस्ततः सप्तभिः सत्रनुषेण विवर्जितस्व गुणितो हीनो द्विपञ्चाशता तन्मूलेष्टयुते ऋते च दशभिः जातं द्वयं रुहितं राशिं वेत्सि चञ्चलाक्षमलां बाले विलोमक्रिया इष्टकर्म उद्देशकालापवदिष्टराशिः क्षुण्णोर्दांशे रहितो युतो वा इष्टाहतं दृष्टमनेन भक्तं राशिर्भवेत् प्रोक्तमिति इष्टकर्म पञ्चघ्नः स्वत्रिभागो नो दशभक्तः समन्वितः राशे स्रंशार्धपादैः स्यात् को राशिर्द्यूनसप्ततिः अमलकमलराशे स्रंशपञ्चांशषष्ठैः त्रिनयनहरिसूर्यायेन तूर्येण चार्या गुरुपदमदषड्भिः पूजितं शेषपद्मैः सकलकमलसङ्ख्यां क्षिप्रमाख्याहितस्य स्वार्धं प्रादात् प्रयागे नवलवयुगलं यो वशेषाच्च काश्यां शेषाङ्घ्रिं शुल्कहेतोः पतिदशमलवान् षट्च शेषाद्गयायां शिष्टा निष्कत्रिषष्ठिरुनिजगृहमनया तीर्थपान्तः प्रयातः तस्य द्रव्यप्रमाणं वद यदि भवता शेषजाते श्रुताः स्यात् पञ्चांशोलिकुलात् कदम्बमगमत्रंशशिलीन्द्रन्तयोः विश्लेषस्त्रिगुणो मृगाक्षिकुटजन्दोलायमानो परः कान्ते खेदकमालती परिमलप्राप्तैककालप्रिया दूताहूतैतस्ततो भ्रमति खे भृङ्गोलसङ्ख्यां वद सङ्क्रमणं योगोऽन्तरेणोनयुतोर्नितस्थौ राशिस्मृतौ सङ्क्रमणाख्यमेतत् ययोर्योगः शतं सैकं वियोगः पञ्चविंशतिः तौ राशिवदमे वत्स वेत्सि सङ्क्रमणं यदि वर्गान्तरं राशिवियोगभक्तं योगस्ततः प्रोक्तवदेव राशिः राश्योर्योर्वियोगोष्टौ तत्कृत्योश्च चतुश्चति विवरं ब्रूहि तौ राशि शीघ्रं गणितकोविद वर्गकर्म इष्टकृतिरष्टगुणिता व्येकादलिता विभाजितेष्टेन एकस्यादस्तकृतिर्दलिता सैका परो राशिः रूपं द्विगुणैश्चरतं श्रेष्ठं प्रथमोऽथवा परो रूपं कृतिवियुतिव्येके वर्गौ स्यादाययोर्राश्योः राश्योरयोः कृतिवियोगयुतिर्निरेके मूलप्रदे प्रवदतौ मम मित्रयत्र क्लिश्यन्ति बीजगणिते पटवोऽपि मूढाः षोडोक्तबीजगणितं परिभावयन्तः इष्टस्य वर्गवर्गौ घनश्च तावष्टसङ्गुणौ प्रथमः सैको राशिः स्यातामेवं व्यक्तेऽथवा व्यक्ते पाटिसूत्रोपमं बीजं गूढमित्यवभासते नास्ति ऊढमूढानां नैव षोढेत्यनेकधा अस्ति त्रैराशिकं पाटी बीजं च विमलामतिः किमज्ञातं सुबुद्धीनामतो मन्दार्थमुच्यते गुणकर्म गुणघ्नमूलो नयुतस्य राशेर्दृष्टस्य युक्तस्य गुणार्धकृत्या मूलं गुणार्धेन युतं विहीनं वर्गीकृतं पृष्ठुरभीष्टराशिः यदा लवैश्यो नयुतस्य राशिरेकेन भागो नयुतेन भक्त्वा दृश्यं तथा मूलगुणं च ताभ्यां साध्यस्ततः प्रोक्तवदेव राशिः बाले मरालकुलमूलदलानि सप्त तीरे विलासभरमन्तरगान्नपश्यं कुर्वच्च केलिकलहं कलहंसयुग्मं शेषं जले वदमरालकुलप्रमाणम् स्वपदैर्नवभिर्युक्तः स्याच्चत्वारिंशताधिकं
शतं द्वादशकं विद्वन् कस्सराशिर्निगद्यताम् यातं हंसकुलस्य मूलदशकं मेघागमे मानसं प्रोड्डीयस्य पद्मिनीवनमगादष्टांशकोऽम्भस्सटात् बाले बालमृणालशालिनि जले केलीक्रियालालसं दृष्टं हंसयुगत्रयं च सकलां यूथस्य संख्यां वद पार्थः कर्णवधाय मार्गणगणं क्रुद्धोरणे सन्दधेत् तस्यार्धेन निवार्य तच्छरगणं मूलैश्चतुर्भिर्हयान् शल्यं षड्भिरथेषुभिस्त्रिभिरपि छत्रं ध्वजं कार्मुकं चिच्छेदास्य शिरश्शरेण कथिते यानर्जुनः सन्दधेत् लिकुलदलमूलं मालनीयातमष्टौ निखिलनवमभागाश्चालिनी भृङ्गमेकं निशिपरिमललुब्धं पर्ममध्ये निरुद्धं प्रतिरणतिरणन्तं ब्रूहि कान्ते संख्याम् योराशिरष्टादशभिस्समूलैराशित्रिभागेन समन्वितश्च जातं शतद्वादशकन्तमाशु जानीहि पाठ्यां पठुतासि ते चेत् त्रैराशिकादिः प्रमाणमिच्छा च समानजाति आद्यन्तयोस्तः फलमन्यजातिः मध्ये तदिच्छा हतमाद्यहृत्स्यादिच्छाफलं व्यस्य विधिर्विलोमे कुङ्कुमस्य सदलं फलद्वयं निष्कसप्तमलवैस्त्रिभिर्यदि प्राप्यते सपदि मे वणिगवरब्रूहि निष्कनवकेन तत्कियत् प्रकृष्टकर्पूरफलत्रिषष्ट्या चेल्लभ्यते निष्कचतुष्कयुक्तं शतं तदा द्वादशभिः सपादैः फलैः किमाचक्षसखे विचिन्त्य ब्रह्मद्वयेन शाष्टांशा शालितण्डुलखारिका लभ्या चेत्प्रणसप्तत्या तत्किं सपदि कथ्यताम् इच्छावृद्धौ फले ह्रासः ह्रासे वृद्धिः फलस्य तु व्यस्तन्त्रैराशिकं तत्र ज्ञेयं गणितकोविदैः जीवानां वयसो मौल्ये तौल्ये वर्णस्य हैमने भागहारे च राशीनां व्यस्तत्रैराशिकं भवेत् प्राप्नोति चेत् षोडशवत्सरास्त्रीद्वात्रिंशतं 20 वत्सरा किं दुर्वहो निष्कचतुष्कमुक्षा प्राप्नोति दुष्षट्कवः सदाका दशवर्णसु वर्णं चेत् गद्याणकमवाप्यते निष्केणातिथिवर्णं तु तदावद कियन्मिदं सप्ताढकेन मानेन राशौ सस्यस्य मापिते यदि मानशतं जातं तदा पञ्चाढकेन किम् पञ्चसप्तनवराशिकादिकेऽन्योन्यपक्षनयनं फलच्युतां संविधाय बहुराशिदेवदे स्वल्पराशिवदभाजिते फलम् मासे शतस्य यदि पञ्चकलान्तरं स्याद्वर्षे गते भवति किं वद षोडशानां कालं तथा कथय मूलकलान्तराभ्यां मूलं धनं गणककालफले विदित्वा सत्रंशमासेन शतस्य चेत् स्यात् कलान्तरं पञ्चमांशाः मासैस्त्रिभिः पञ्चलवाधिकैस्तैः सार्धद्विषष्ठे फलमुच्यतां किम् विस्तारे त्रिकराकराष्टगमिता दैर्घ्ये विचित्राश्च चेत् रूपैरुत्कटपट्टसूत्रपटिकास्त्रुम् अष्टौ लभन्ते शतं दैर्घ्ये सार्धकरत्रया परपटिः सार्धविस्तारिणी तादृक्किं लभते धृतं वदमणिक्वाणिज्यकं वेति चेत् पिण्डे ये गमिताङ्गुलाः किल चतुर्वर्गाङ्गुला विस्तृतौ पट्टादीर्घचया चतुर्दशकरास्त्रिंशल्लभन्ते शतम् एता विस्तृतिपिण्डदैर्घ्यमितयो येषां चतुर्वर्जिताः पट्टास्ते वद मे चतुर्दश सखे मौल्यं लभन्ते कियत् पट्टाये प्रथमोदितप्रमितयो गव्यूतिमात्रे स्थिताः तेषामानयनाय चेच्च कठिनां ब्रह्माष्टकं भाटकम् अन्ये ये तदनन्तरं निगदितामानैः चतुर्वर्जितास्तेषां का भवतीह भाटकमितिर्गव्यूतिषट्के वद भाण्डप्रतिभाण्डकम् तथैव भाण्डप्रतिभाण्डकेऽपि विधिर्विपर्यस्य हरांशमूल्ये द्रह्मेण लभ्यते हामृषदत्रयं चेत् 30 विपणं वरदाडिमानि आम्रैर्वदाशु दशभिः कतिदाडिमानि लभ्यानि तद्विनिमयेन भवन्ति मित्र इति प्रकीर्णकम् मिश्रव्यवहार
प्रमाणकालेन हतं प्रमाणं विमिश्रकालेन हतं फलं च स्वयोगभक्ते तु पृथक् स्थिते ते मिश्राते मूलकलान्तरे स्तः यद्वेष्टकर्माख्यविधेस्तु मूलं मिश्राच्युतं तत्तु कलान्तरं स्यात् पञ्चकेन शतेनाब्दे मूलं स्वं सकलान्तरं सहस्रं चेत् पृथक् तत्र वद मूलकलान्तरे अथ प्रमाणैर्गुणिता स्वकाला व्यतीतकालग्नफलोद्धृतास्ते स्वयोगभक्ताश्च मिश्रनिघ्ना प्रयुक्तखण्डानि पृथक् भवन्ति यत् पञ्चकद्विकचतुष्कशतेन दत्तं खण्डैस्त्रिभिर्गणकनिष्कशतं षडूनं मासेषु 17 पञ्चसु तुल्यमाप्तं खण्डत्रयेऽपि सफलां मदखण्डसङ्ख्याम् प्रक्षेपका मिश्रहता विभक्ता प्रक्षेपयोगेन पृथक् फलानि पञ्चाशदेकसहिता गणकाष्टषष्टिः पञ्चोनिता नवतिरादिधनानि येषां प्राप्ताभिमिश्रितधनैस्त्रिशतीत्रिभिस्तैर्वाणिज्यतो वद विभज्य धनानि तेषां भजेच्छिदंशैरथतैर्विमिश्रैर्रूपं भजे स्यात् परिपूर्तिकालः ये निर्जरादिनदिनार्धतृतीयषष्ठैः सम्पूरयन्ति हि पृथक् पृथगेव मुक्ताः वापि यदा युगपदेव सखे विमुक्ताः ते केन वा सरलवेन तदा वदाशु पण्यैः समूल्यानि भजेत् स्वभागैर्हत्वा तदैक्येन भजेञ्च तानि भागांश्च मिश्रेण धनेन हत्वा मूल्यानि पण्यानि यथाक्रमौ स्युः सार्धं तण्डुलमानकत्रयमहो धर्मेण मानाष्टकं मुद्गाणां च यदि त्रयोदशमिता एतावणिक्काकिणीः आदायार्पय तण्डुलांशयुगलं मुद्गैकभागान्वितं क्षिप्रं क्षिप्रभुजो व्रजे मह्यतः सार्थोग्रतो यास्यति कर्पूरस्य वरस्य निष्कयुगलेनैकं फलं प्राप्यते वैश्यानन्दनचन्दनस्य च फलं ब्रह्माष्टभागेन चेत् अष्टांशेन तथा गरोः फलदलं निष्केण मे देहितान् भागैरेकषोडशाष्टकमितैर्धूपं च कीर्षाम्यहम् नरघ्नदानो नितरत्नशेषैरिष्टेरुतेस्तु खलु मूल्यसङ्ख्याः शेषैः ते शेषऋते पृथक्स्तैरभिन्नमूल्यान्यथवा भवन्ति माणिक्याष्टकमिन्द्रनीलदशकं मुक्ताफलानां शतं सद्वज्राणि च पञ्चरत्नवणिजां येषां चतुर्णां धनं सङ्गस्नेहवशेन ते निजधनात् दत्त्वैकमेकं मिथौ जातास्सुल्लदनाः पृथग्वद सखे तद्रत्नमूल्यानि मे सुवर्णमिश्रम् सुवर्णवर्णाहतियोगराशौ स्वर्णैक्यभक्ते कनकैक्यवर्णः वर्णो भवेच्छोधितहेमभक्ते वर्णोद्धृते शोधितहेमसङ्ख्या विश्वार्करुद्रदशवर्णसुवर्णमाशाः दिग्वेदलोचनयुगप्रमिताः क्रमेण आवर्तितेषु वदतेषु सुवर्णवर्णं तूर्णं सुवर्णगणितज्ञवणिक्यदित्वं तेषोधनेन यदि 20रुक्तमाशाः षोडशद्रविणवर्णमिति सदाका चेच्छोदितं भवति षोडशवर्णहेम ते 20 कतिवदाशु भवन्ति माशाः स्वर्णैक्यनिघ्नोऽद्युतिजातवर्णात् सुवर्णतद्वर्णवधैक्यहीनात् अज्ञाप्तवर्णात् निजसङ्ख्ययाप्तम् अज्ञातवर्णस्य भवेत् प्रमाणं दशेशवर्णा वसुनेत्रमाशा अज्ञातवर्णस्य षडेतदैक्ये जातं सखे 12 सुवर्णम् अज्ञातवर्णस्य वदप्रमाणम् स्वर्णैक्यनिघ्नो यदि जातवर्णः स्वर्णघ्नवर्णैक्यवियोजितश्च अहेमवर्णाग्निजयोगवर्ण विश्लेषभक्तो विदिताग्निजौ स्यात् दशेन्द्रवर्णा गुणचन्द्रमाशा किञ्चित् तथा षोडशकस्य तेषां जातयुतौ 12 सुवर्णं कतीहते षोडशवर्णमाशाः साध्येनो नो नल्पवर्णो विधेयः साध्यो वर्णस्वल्पवर्णो नितश्च इष्टक्षुण्णे शेषके स्वर्णमाने स्यातां स्वल्पानल्पयोर्वर्णयोस्ते हाटकगुटिके 16-दशवर्णे तद्युतौ सखे जातं 12 चेद्ब्रूहितयो स्वर्णमाने मे छन्दश्चित्यादिः
एकाद्येकोत्तरा अङ्का व्यस्ता भाज्याक्रमस्थितैः परः पूर्वेण सङ्गुण्य तत्परः तत्परेण च एकद्वित्रादिभेदास्युः इदौ साधारणं स्मृतम् छन्दश्चित्तित्तरे छन्दस्सुपयोगोऽसि तद्विदाम् मूषावहनभेदादौ खण्डमेरौ च शिल्पके वैद्यके रसभेदीये तन्नोक्तं विस्तृतेर्भयात् प्रस्तारे मित्रासुः पादे व्यक्तयः कति एकादि गुरवश्चाशु कति कत्युच्यतां पृथक् एकद्वित्रादिमूषावहनमिति महो ब्रूहि मे भूमिवर्तुर् हरमे रम्येश्च मूषे चतुरविरचिते लक्षणशाला विशाले एकद्वित्रादियुक्त्या मधुरकटुकषायाम्लकक्षारतियुक्तैः एतस्मिन् षड्रसैः सुरगणः कतिपदव्यञ्जने व्यक्तिभेदाः श्रेणिव्यवहार सैकपदघ्नपदार्णमतैकाद्यङ्कयुते किल सङ्कलिताख्या साद्वियुतेन पदेन विनिघ्नी स्यात् त्रिरुता खलु सङ्कलितैक्यम् एकादीनां नवान्तानां पृथक् सङ्कलितानि मे तेषां सङ्कलितैक्यानि चाचक्षसकलं धृतं द्विघ्नपदं कुयुतं त्रिविभक्तं सङ्कलितेन हतं कृतयोगः सङ्कलितस्य कृते सममेकाद्यङ्कघनैक्यमुदाहृतमाद्यैः तेषामेव च वर्गैक्यं घनैक्यं च वदधृतम् इति कृतिसङ्कलनामार्गे कुशला यदि ते मतिः वेकपदघ्नतयो मुखयुक् स्याद् अन्त्यधनं मुखयुग्दलितं तत् मध्यधनं पदसङ्गुणितं तत्सर्वधनं गणितं च तदुक्तम् आद्ये दिने ब्रह्मचतुष्टयं दत्त्वा द्विजेभ्यो नुदिनं प्रवृत्तः दातुं सखे पञ्चचयेन पक्षे ब्रह्मावदद्रा कथितेन दत्ताः आदि सप्तचयः पञ्च गच्छोष्टौ यत्र तत्र मे मध्यान्तधनसङ्ख्येके वद सर्वधनं च किं गच्छन्ते गणिते वदनं स्याद्वेकपदघ्नचयार्धविहीने पञ्चाधिकं शतं श्रेणीफलं सप्तपदं किल चयन्त्रयं वयं विद्मो वदनं वदनन्दन गच्छऋतं धनमादिविहीनं वेकपदार्धऋतं च चयः स्यात् प्रथममगमदन्ना योजने योजनेशः तदनुकयासौ ब्रूह्यातोद्भवृद्ध्या अधिकरिहरणार्थं योजनानामशीत्या त्रिपुनगरमवाप्तः सप्तरात्रेण धीमन् श्रेणीफलादुत्तरलोचनघ्नाच्चयार्धवक्त्रान्तरवर्गयुक्तात् मूलं मुखोऽनञ्चयखण्डयुक्तं च यो धृतं गच्छमुदाहरन्ति ब्रह्मत्रयं यः प्रथमेन दत्त्वा दातुं प्रवृत्तो द्विचयेन तेन शतत्रयं षष्ठधिकं द्विजेभ्यो दत्तं कियद्भिर्दिवसैर्वदाशु विषमे गच्छे वेके गुणगस्थाप्यः समेर्धिते वर्गः गच्छः क्षयान्तमन्त्याद्वस्तं गुणवर्गजं फलं यत्तत् वेकं वेकगुणोद्धृतमादिगुणं स्यात् गुणोत्तरे गणितं पूर्वं वराटकयुगं येन द्विगुणोत्तरं प्रतिज्ञातं प्रत्यहमर्धिजनाय सह मासे निष्कान्ददादिकति आदिर्द्वयं सखे वृद्धिः प्रत्यहं त्रिगुणोत्तरा गच्छः सप्तदिनं यत्र गणितं तत्र किं वद पादाक्षरमिते गच्छे गुणवर्गजफलं च ये द्विगुणे समवृत्तानां संख्या तद्वर्गो वर्गवर्गश्च सस्वपदो नौ स्यातां वर्गसमानां च विषमानां समानामर्धतुल्यानां विषमानां पृथक् पृथक् वृत्तानां मुदमे संख्यामनुष्टुप् छन्दसि धृतम् इति श्रीभास्करीये लीलावत्यां प्रथमः खण्डः।